ఓం శ్రీ మహాలక్ష్మీదేవ్యై నమ శ్రీ అష్టలక్ష్మి స్తోత్రం ఈ స్తోత్రం శ్రీ మహాలక్ష్మి యొక్క ఎనిమిది రూపాలను స్థుతిస్తుంది ఈ స్తోత్ర పారాయణం వలన కేవలం భౌతిక సంపద మాత్రమే కాకుండా జీవితానికి అవసరమైన అన్ని రకాల శ్రేయస్సులను కలుగజేస్తుంది లక్ష్మీదేవి యొక్క ఒక్కొక్క రూపం పూజించుట వలన కలిగే ఫలితాలు ఆదిలక్ష్మి ఆధ్యాత్మిక జ్ఞానం శాంతి ధాన్యలక్ష్మి ఆహారం పంటల సమృద్ధి ధైర్యలక్ష్మి అనంతమైన ధైర్యం ఆత్మవిశ్వాసం గజలక్ష్మి విజయం అధికారం సంతానలక్ష్మి సంతానం వంశాభివృద్ధి విజయలక్ష్మి లక్ష్య సాధన అన్నింటా విజయం విద్యాలక్ష్మి జ్ఞానం విద్య ధనలక్ష్మి ఆర్థిక స్థిరత్వం సంపద అందువలన ఈ స్తోత్రాలను భక్తి శ్రద్ధలతో పారాయణం చేద్దాం ఆదిలక్ష్మి सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हे ममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुलभाषिनि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदा पालय धान्यलक्ष्मि अयिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदा पालय धैर्यलक्ष्मि जय वरवर्णिनि वैष्णविभार्गविमन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय मां गजलक्ष्मि जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृतपरिजनमण्डितलोकनुते हरिहरब्रह्मसुपूजितसेविततापनिवारणपादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय मां सन्तानलक्ष्मि अयि खगवाहिनि मोहिनिचक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिनि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि सदा पालय जय कमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुति वैभववन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदा पालय विद्यालक्ष्मि प्रणतसुरेश्वरि भारतिभार्गविशोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषणशान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदनकामिनि विद्यालक्ष्मि सदा पालय मां धनलक्ष्मि धिमि धिमिधिन्धिमिधिन्धिमिधिन्धिमि दुन्धुभिनादसुपूर्णमये घुम घुम घुङ्घुम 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 शङ्ख निनादसुवाद्यनुते वेदपुराण इतिहास सुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम् इति श्री अष्टलक्ष्मीस्तोत्रम् sampurnam